गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सर्वेभ्यः श्रोतृभ्यः नमो नमः। साप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां समेषां स्वागतम्। अहमस्मि कार्यक्रमस्योद्घोषिका ऋचा झा। आगच्छन्तु अस्य साप्ताहिकी कार्यक्रमस्य प्रारम्भं कुर्मः सुभाषितेन, यत् प्रस्तौति अस्माकं सहयोगी पुरुषोत्तम शर्मा। षड्दोषाः पुरुषेणेह हातव्या भूतिमिच्छता निद्रा तन्द्रा भयं क्रोध आलस्यम दीर्घसूत्रता। अर्थात अपना भला चाहने वाले व्यक्ति को 6 दोषों को दूर कर देना चाहिए। ये 6 दोष नींद, चिंता, आलस्य, डर और अधिक समय तक किसी कार्य को खींच कर रखना, ये 6 दोष हैं। धन्यवाद। अधुना क्रमो वर्तते अग्रिमस्य प्रसङ्गप्रभागस्य, यत्र अद्य रिङ्कू जोशी प्रस्तौति कानिचन श्लोकानि। वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतिः परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षः स्थलस्थितं राधानुगं राधिकेष्टं राधापहृतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहृतपद्ममध्ये च वसन्तं सन्ततं शुभं राधा सहचरं शश्वद् राधाज्ञा परिपालकं ध्यायन्ते योगिनो योगान् सिद्धाः सिद्धेश्वराश्चयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनम्। अहो मधुरा कर्णप्रिया च वाणी। श्रोतृवृन्दाः, सम्प्रति सप्ताहस्य प्रमुखाः वार्ताः आदाय उपस्थितास्ति निधिः झा। आगच्छन्तु जानीमः साप्ताहिकी वार्ताः। बिहार राज्ये मतदातृ सूचेः पुनरीक्षण समाह्वान याचिकायां शीर्ष न्यायालय पक्षतः विपक्षः नैव अवाप्नोत् सहयोगम्। शीर्ष न्यायालयेन मध्यावधिके आदेशे प्रक्रियावरोधनार्थं निराकृतम्। आयोगः मतदातृपत्रम्, आधारपत्रकं, राशनपत्रकं चापि स्वीकुर्यात् इति न्यायालयेन परामृष्टम्। 5 देशानां यात्रायाः अनन्तरं स्वदेशं प्रति आगतः प्रधानमन्त्री श्री नरेन्द्र मोदी भाजपेति दलेन उक्तं यत् प्रधानमन्त्रिणः नेतृत्वे भारतस्य सम्माननम् अभिवृद्धम्। देशस्य विदेशनीतिः सर्वव्यापिनी संवृत्ता इति। श्रावणमासस्य समारब्धे सति मन्दिरेषु श्रद्धालु शिवभक्तानां सम्मर्दः दृश्यमानः। दिल्लीतः देवभूमिं यावत् गुञ्जायमाना हर हर महादेव उद्घोषाः कांवड़ यात्रिणां सुविधायै सुरक्षायै च सर्वविध सज्जता क्रियमाणा। देशे वृष्टिक्रमः प्रवर्तमानः। अनेकेषु क्षेत्रेषु जनजीवनं दुष्प्रभावितम्। पर्वतेषु क्षेत्रेषु च अतिवृष्टेः संभावना। धन्यवादः। अयि श्रोतारः, साम्प्रतं प्रस्तूयते अस्माभिः विशिष्टः ज्ञानविज्ञानप्रभागः। एतस्मिन् अनुभागे वयं संस्कृतभाषया उत वा भारतीयपरम्परया सम्बद्धान् जनान् च आमन्त्रयामः, येषाम् अनुभवेभ्यः वयं नवदृष्टिं प्रेरणां च प्राप्नुमः। अद्य अस्मिन् प्रभागे अस्माभिः सह उपस्थितो अस्ति अस्माकं सहयोगिना सुरेशचन्द्र शर्मणा सह भाषानुवाद विद्वांसः डॉक्टर रविलाल हांसदा वर्यः। संस्कृत सूक्ति सौरभेण सुरभिताः प्रियाः श्रोतृवर्याः। संस्कृत जगति एतादृशाः नैके विद्वांसः यहि ग्रन्थानां विभिन्नासु भाषासु अनुवादः कृतः। एतस्मिन् क्रमे नैकेषां ग्रन्थानां संथाली भाषायाम् अनुवादकाः युव शास्त्रज्ञाः शोधच्छात्राः रविलाल हांसदा वर्याः अद्य आकाशवाण्याम् अस्माभिः सह संवादाय विराजन्ते।
हांसदा वर्याणां हर्षातिरेकाभिनन्दनवचोभिः आकाशवाणी पक्षतः अहं सुरेश चंद शर्मा हार्दिकम् अभिनन्दनं स्वागतञ्च करोमि। माम् अत्ताहूय सुष्ठु स्वागतवचोभिः आप्लावित वदभ्यः सुरेश महाभागेभ्यः धन्यतावचांसिं विनिवेदयामि। मान्यवर्याः संवादप्रभागस्य एतस्य प्रथमे अंशे प्रश्नः यत् आदिवासीक्षेत्रेषु यत्र शिक्षायाः महद् अभावः तत्र जनिं सम्प्राप्य भवतः संस्कृतक्षेत्रे रुचिः कथम् उत्पन्ना इति ज्ञातुमिच्छामः। विदितमेव सर्वेषां यत् आदिवासीक्षेत्रेषु अद्यावधि अपि शिक्षायाः महत् अभावः सन्दृश्यते। तादृशेषु एव क्षेत्रेषु तैः जनैः सह उषित्वा अहमपि मदीयबाल्यकालां यापितवान्। ततः दुर्गम वनेषु आवश्यकसंसाधनानाम् अभावेन पर्णकुटीरादिषु अवस्थानम्, उदरपूर्त्यर्थं वन्यजन्तूनाम् आखेटनम्, अपि च शिक्षायाः अभावेन आदिनम् इतस्ततः अटनम्, एवमेव समयः व्यतीतः। अनन्तरं नवमी कक्षायां संस्कृतभाषायाः अध्यापकः श्रीमन्तानाम् उमेशकुमारपाण्डेयमहोदयानां मार्गदर्शनेन संस्कृते महती रुचिः उत्पन्ना। अपि च अस्यामेव भाषायां स्नातकस्तरे स्वर्णपदकमपि सम्प्राप्तम्। सम्प्रति अहं श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये शिक्षाशास्त्री कक्षायां पठन्नस्मि। मान्यवर्याः भवद्भिः साधु उक्तम्। सम्प्रति प्रश्नः यत् भवद्भिः एतावता केषां संस्कृतग्रन्थानां स्वसन्थाली भाषायाम् अनुवादः कृतः कृपया ज्ञापयन्तु। संस्कृतभाषाम् अध्ययनेन अस्यां भाषायां ज्ञानभण्डारं दृष्टवान्। संस्कृतग्रन्थैः अस्माकम् आदिवासीजनाः ये संस्कृत अनभिज्ञाः सन्ति ते अपि अनया भाषया परिचिताः स्युः इति धिया अहम् अनुवादम् अकरवम्। तत् एतावता मया वाल्मीकिरामायणस्य आद्योपान्तं सन्थाली भाषाकरणं विहितम् अस्ति। अस्याः प्रतिलिपिः मार्च मासे प्रकाशिता भविष्यति। सममेव महाभारतग्रन्थस्य अनुवादः तावत् प्रचलन् अस्ति। अतः परं तुलसीदासकृत रामचरितमानसस्य अपि एतस्यां भाषायाम् अनुवादं करणीयम् इत्यपि मनसि वर्तते। एवञ्च हनुमान चालीसायाः अपि सन्थाली भाषायाः वल्चीकी लिपि माध्यमेन मया रचितम्। महाभागाः संस्कृतभाषायाः प्रचारार्थं प्रसारार्थं च भविष्ये का योजना आश्रियते इति वयं ज्ञातुमिच्छामः। मम लक्ष्यं वर्तते यत् कण्ठे कण्ठे संस्कृतम् एवञ्च गेहे गेहे रामचरितम् इत्यादिषु घोषैः न केवलं जनाः परिचिताः भवेयुः, अपि तु स्वजीवने अपि ताः उक्तयः अनुपालयेयुः। संस्कृतविज्ञानम् आविश्वे अपि शूरभि पङ्कजमिव विलसेत्। सर्वेपि पुनः वैदिकपद्धतिं प्रति आकर्षिताः स्युः इत्येव लक्ष्यं सन्धार्य एतेषु कार्येषु संलग्नो अस्मि अहम्। यतः महाकविभर्तृहरिणा नीतिशतके अपि उक्तम् अस्ति, साहित्यसङ्गीतकलाविहीनः साक्षात् पशुपुच्छविषाणहीनः तृणं न खादन्नपि जीवमानः
तद्भागधेयं परमं पशूनां। तात्पर्यम् अस्ति यत् वयं तु मानवजीवाः स्मः। वयं यदि परेषां कृते किञ्चिदपि न करिष्यामः तत् ये जीवान् जन्तवः सन्ति ते तु किमपि न कर्तुं शक्नुवन्ति। उक्तमपि अस्ति संस्कृतभाषायां, स जातो येन जातेन याति वंशः समुन्नतिं परिवर्तने संसारे मृतः को वा न जायते। अर्थात् अस्मिन् लोके ये केऽपि जन्म प्राप्तवन्तः एतावत् पर्यन्तम् अस्मिन् संसारे सन्ति तेषां मृत्युः तु निश्चयः अस्ति। तेषां जनानां जीवनं सफलं मन्यन्ते येषां जनानेन जीवनयापनेन परेषां जीवनं साहाय्यं प्राप्तवन्तः। मान्यवर्याः संवादप्रभागस्य एतस्य अन्तिमे अंशे वयं श्रोतुमिच्छामः भवता स्वसन्थाली भाषायाम् अनूदितं कमपि संस्कृतश्लोकमेकं कृपया श्रावयतु, यथा मा निषाद प्रतिष्ठाम् इत्यादयः वयं श्रोतुमिच्छामः, कृपया श्रावयन्तु। मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रञ्च मिथुनादेकमवधि काममोहितम् इत्यस्य संथाली भाषायाम् अनुवादम्। हे शिकारिया, आमदो अडिदिन हबीज शांति और सम्मान दो बामन्यामा चेदा से आमदो क्रोंज और क्रोंजी चेणे तकिना ओकु कमी अक्तोरे क्रोंज दम तुन गोज की दिया। महोदयाः भवद्भिः प्रतिपादितैः संथाली भाषानुवादपरैः वचोभिः वयं धन्याः। आकाशवाणी पक्षतः पौनः पुण्येन हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। आकाशवाण्याः कार्यकर्तृभ्यः अपि च श्रोतृवृन्देभ्यः पौनः पुण्येन धन्यवादान् समर्पयामि। मन्येऽहं यत् अनेन संवादेन भवन्तः सर्वे लाभान्वितं भविष्यन्ति। अयि प्रियाः श्रोतारः, अधुना क्रमो वर्तते संस्कृत दिग्दर्शनस्य, यत्र साधना शर्मा संस्कृतभाषायाः तत्सम्बन्धितानां च वार्ताः प्रस्तौति। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये गुरुपूर्णिमावसरे अभिनवोत्सवः आमानितः। उत्तरप्रदेशे वैश्विक संस्कृत मंचेन एकदिवसीया राष्ट्रिया संगोष्ठी आयोजिता। कुमार भास्कर वर्म पुरातन संस्कृत अध्ययन विश्वविद्यालये एका शास्त्र मंथनम् इति आयोजितम्। केन्द्रीय संस्कृत विश्वविद्यालये एकीकृत शिक्षक शिक्षा कार्यक्रमे उत्तीर्णानां छात्राणाम् आवेदनानि आमन्त्रितानि। केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरे निदेशकेन प्रोफेसर रमाकान्त पाण्डेयेन आम्राणां पादपाः आरोपिताः। केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री रघुनाथ कीर्ति परिसरे द्विदिवसीया राष्ट्रिय संगोष्ठी आयोजिता। अस्य विषयः अस्ति शास्त्राधारित शिक्षा परम्परायाः संरक्षणाय गुरुकुल प्रणाल्याः पुनरुत्थानस्य आवश्यकता राष्ट्रिय शिक्षा नीति इत्यस्य सन्दर्भे। अस्तु, चलामस्तावत् अग्रिमं बालवल्लरी प्रभागं प्रति, यत्र अद्य अस्माकं सहयोगिनी सुषमा कुमारी प्रस्तौति एकां कथाम्। बालाः शरीरबलात् बुद्धिबलस्य महत्त्वं कथम् अधिकम् इति एषा कथा प्रतिपादयति। एतां कथां वयं पठामः। एकस्मिन् वने एकः नित्यजलपूर्णः महान् सरोवरः अस्ति। कदाचित् एकं पिपासाकुलं गजयूथं वनान्तरात् तत्र आगच्छति। तस्मिन् सरोवरे ते गजाः स्वेच्छया जलं पीत्वा स्नात्वा क्रीडित्वा च सूर्यास्तसमये निर्गच्छन्ति। तस्य च सरोवरस्य तीरे समन्तात् सुकोमलभूमौ बहूनि शशकबिलानि सन्ति, येषु बहवः शशकाः निवसन्ति। गजानां परिभ्रमणेन तेषु बिलेषु निवसन्तः बहवः शशकाः क्षतविक्षताः भवन्ति, केचन पुनः मृताः अपि भवन्ति। अतः शशकाः भीताः चिन्तामग्नाः च भवन्ति। ते दुःखम् अनुभवन्ति। स्वरक्षार्थं च ते उपायं चिन्तयति। गजराजः शशकराजेन सह सरोवरस्य समीपं गच्छति। सः जले चन्द्रस्य प्रतिबिम्बं पश्यति, चकितः च भवति। सः भयेन चन्द्रं नमति।
ततः सः गजयूथेन सह अन्यत्र गच्छति। सः गजयूथः पुनः कदापि तस्य सरोवरस्य समीपं न आगच्छति। शशकाः तत्र सुखेन तिष्ठन्ति। सत्यमेव उक्तं, बुद्धिः सर्वार्थसाधिका। प्रियाः सहृदयाः श्रोतारः, इदानीम् अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र अस्माकं सहयोगिनी मुदिता वेतालः श्रावयति संस्कृत हिंदी कुमाऊनी भाषासु नानाविध वाक्यानि। प्रथमं वाक्यमस्ति उपनिषदः हिन्दूधर्मस्य महत्वपूर्णाः श्रुतिधर्मग्रन्थाः सन्ति। पहला वाक्य है उपनिषद हिंदू धर्म के महत्वपूर्ण श्रुति ग्रंथ हैं। कुमाऊनी में उपनिषद हिंदू धर्मक बहुते महत्वपूर्ण श्रुति धर्म ग्रंथ हैं। द्वितीयं वाक्यमस्ति उपनिषदां संख्या अष्टोत्तरैकशतप्राया अस्ति। दूसरा वाक्य है उपनिषदों की संख्या लगभग 108 है। कुमाऊनी में उपनिषद लगभग 108 हैं। तृतीयं वाक्यमस्ति मुख्याः उपनिषदः त्रयोदश सन्ति। तीसरा वाक्य है मुख्य उपनिषद 13 हैं। कुमाऊनी में मुख्य उपनिषद 13 हैं। चतुर्थं वाक्यमस्ति उपनिषदः संस्कृते उपनिबद्धाः सन्ति। चौथा वाक्य है उपनिषद संस्कृत में लिखे गए हैं। कुमाऊनी में उपनिषद संस्कृत में लिखी गई। पंचमं वाक्यमस्ति उपनिषदः वेदांत इति कथ्यन्ते। पांचवा वाक्य है उपनिषद वेदांत कहलाते हैं। कुमाऊनी में उपनिषदों हैं वेदांत कुनि। धन्यवादाः। श्रोतृजनाः, अधुना आगतोऽस्ति समयः प्रस्थानवेलायाः। किन्तु अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् अङ्कमादाय पुनः उपस्थास्यामहे। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टिप्रक्रियां च अवश्यमेव प्रेषयन्तु। अस्माकम् ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। नमो नमः। गिरीश नरेश परेश महेश बिलेश यभूषण भो सांब सदा शिव शंभो शंकर शरणं मे तव चरणयुगम्। उमया दिव्य सुमंगल विग्रहया लिंगित वामांग विभो सांब सदा शिव शंभो शंकर शरणं मे तव चरणयुगम्। पूरी कुरु मामद्यमनाथं दूरी कुरु मे दुरितं भो सांब सदा शिव शंभो शंकर शरणं मे तव चरणयुगम्। शिवाय नमः शिवाय नमः शिवाय नमः ॐ नमः शिवाय शिवाय नमः शिवाय नमः शिवाय नमः ॐ नमः शिवाय। वर मानस हंस चराचर जनन स्थिति लय कारण भो सांब सदा शिव शंभो शंकर शरणं मे तव चरणयुगम्। अंतःकरण विशुद्धिं भक्तिं च त्वयि सतिं प्रदेहि विभो सांब सदा शिव शंभो शंकर शरणं मे तव चरणयुगम्। करुणावरुणालयमयि दास उदासस्तवोचितो न विभो सांब सदा शिव शंभो शंकर शरणं मे तव चरणयुगम्। शिवाय नमः